जगद्व्यापिनीं वीणा पुस्तकधारिणीं अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। ओहो लिटि रूपाणि अस्माभिर्विचारितानि तत्र अस्माभिः कृधातोरनुप्रयोगः आदौ विचारितः एवमेव अस् धातोः भूधातोश्च अनुप्रयोगो भवति। कृ भू अस् एतेषां त्रयाणां धातूनाम् अनुप्रयोगो भवति। यथा कृ धातुः तथैव भूधातोः अपि अनुप्रयोग भूधातुः अनुप्रयुज्यते तर्हि किं रूपं स्यात्? एधां बभूवा इति स्यात्। अत्र कश्चन विशेषः वर्तते। यदा कृधातुरनुप्रयुक्तः तदा तत्र आं प्रत्ययवत् कृञोनुप्रयोगस्य इति सूत्रम् अस्माभिर्विचारितमासीत्। तन्नाम एधधातोः यत् पदं भवति परस्मैपदं वा आत्मनेपदं वा भवति तथैव कृधातोरेव परस्मैपदं वा आत्मनेपदं वा भवेत् इति कृधातोः विषये कश्चन नियमः वर्तते। किन्तु सः नियमः भूधातोर्विषये अस्धातोर्विषये च न भवेत्। आं प्रत्ययवत् कृञोनुप्रयोगस्य इति सूत्रं भूधातोर्विषये वा अस् धातोर्विषये वा न प्रवर्तते। तत्र तु परस्मैपदाः एव भवेयुः, परस्मैपदप्रत्ययाः एव भवेयुः। यथा एधां बभूवा, अत्र परस्मैपदम् एव योजितम्। एधां बभूवा, एधा मासा इति। इतः परम् एधिता, लुट् लकारः, लुट् लकारः लुटः स्थाने किं भवेत्? तिबादेशः, त त त आतां झ, थास् आतां ध्वम्, इड्वहि महिं, एते प्रत्ययाः आत्मनेपदप्रत्ययाः। त अत्रापि लुट् इत्यस्यापि टित्वं वर्तते। टित आत्मनेपदानां टेरे इति ए आदेशः भवेत्। एधा ते इति भवेत्। किन्तु ततः परं किं भवेत्? लुटः प्रथमस्य डारौ रसः इत्यस्ति।
नुटः प्रथमस्य प्रथमपुरुषस्य स्थाने डा रौ रस् एते आदेशा भवेयुः इत्यस्ति। तस्मात् लुटः प्रथमस्य डारौ रसः। इति ते इत्यस्य स्थाने डा इत्यादेशो भवेत्। ये धा इति कथम एध एध डा इति भवेत्। अत्र डा इत्यत्र डकारः इत् किं सूत्रम्? डा इत्यत्र डकारस्य इत्संज्ञाविधायकं सूत्रं चुटु। तस्मात् एध आ इत्येव स्यात्। एध आ एध आ इति स्यात्। अधुना किं भवेत्? स्यतासी लृलुटोः इति तास् प्रत्ययः भवेत्। एध तास् तास् आ इति भवेत्। अत्र तास् इति आर्ता इति आर्धधातुकं तास् वलादिः वलादिः वलादि आर्धधातुकम् आर्धधातुकस्य ड्वलादेः इति इडागमः स्यात्। एध इतास् आ इति भवेत्। अधुना किं स्यात्? डा इति डित् डित्वसामर्थ्यात् अभस्यापि टेर्लोपः इत्यस्माभिः पूर्वं भूधातोर्विषये दृष्टम्। स्मर्यते वा न वा इति न जाने, तत्र पूर्वं यदुक्तं तद् स्मर्यताम्। अत्र टिलोपो भवेत्। डा इत्यत्र डित्वं वर्तते, डित्वात् टिलोपो भवेत्। तस्मात् अत्र तकारः एव, इकारश्च तकारश्च इकारश्च तकारश्च अवशिष्येते। एध इत् आ एधिता। एधिता आताम्। अत्रापि आदौ टेः ए आदेशः। एध आते इति भवेत्। ततः परं रौ एध रौ एध रौ इति भवेत्। ततः परं किं भवेत्? इतास् एध इतास् तत्र तास् तास् प्रत्ययः इडागमश्च रौ। अत्र सकारः वर्तते, तस्मात् परः रेफो वर्तते। किं सूत्रं? सस्य न सूत्रं किं न तत्तु सकारे परे भवेत्, रेफे परे
रीच इति सूत्रम् अस्ति। रीच रीच सकारस्य लोपो भवेत्। एध इता रौ एधिता रौ इति भवेत्। एधिता रौ एधिता एधिता रौ स इत्यस्ति। इतास इति एध इतास एध इतास अत्र झ झस्य स्थाने रस्स आदेशो भवेत्। रस्स अत्र रीचा रीचा इति सकारस्य लोपः। एधितारस् इति भवेत्। रुत्व विसर्गौ एधितारः। एधिता एधितारौ एधितारः। अत्र विशेषः नास्ति प्रायः भूधातोः इव। थासस्से इति सूत्रं वर्तते न तत्तु दृष्टमेव। एध इतास थास थास मध्यमपुरुषः। तत्र तितः लस्य थासः से आदेशो भवेत्। थासः से एध इतास से इति। अधुना किं भवेत्? तासस्त्योर्लोपः सकारस्य लोपो भवेत् सकारे परे। तास इत्यस्य अस्स इत्यस्य च तास प्रत्ययस्य अस् धातोश्च यः सकारो वर्तते तस्य लोपो भवेत् सकारे परे। एध इता से एधिता से एधिता से इति। अत्र तिता आत्मनेपदानां टेरे एध इथास आथे इति भवेत्। तेह स्थाने ए आदेशो भवेत्। एधिता इतास अत्र तु ता एव अल्पप्राणः। एधिता साथे एधिता साथे एधितासे एधिता साथे। अत्र बहुवचनार्थं कश्चन सूत्रः किञ्चित् सूत्रं वर्तते। धी च धी च धी इति सप्तम्यन्तं नंबर 25 पदस्य इति न अपेक्षितं। पूर्वत्रासिद्धं तु वर्तते एव। सस्यलोपः सस्यलोपः सस्य सस्य नाम सकारस्य इत्यर्थः। लोपः
अत्र प्रत्यये इति अध्याहार्यम्। प्रत्यये इति यद्यपि प्रत्यये इत्यनुवृत्तिर्नास्ति तथापि अस्माभिः प्रत्यये इति इति पदम् अध्याहार्यं भवति। अध्याहार्यं मीन्स् तस्य आदेशः करणीयः अस्माभिः। धि इति प्रत्यये इत्यस्य विशेषणं भवेत्, तस्मात् तदादिविधिः धादौ प्रत्यये धकारादौ प्रत्यये इति भवेत्। सस्य स्थाने लोपः आदेशः धकारादौ प्रत्यये परे इति। सस्य लोपः प्रायः सर्वत्र अस्माभिः सस्य लोपः इत्येव उच्यते, किन्तु वस्तुतः तस्य अर्थः सस्य स्थाने लोपः आदेशो भवति इति। धि च धादौ प्रत्यये परे सस्य लोपः धादौ इतास् द्वे इत्यस्ति ध्वम् थास् आथाम् ध्वम्। अत्र किं भवेत्? एटित आत्मनेपदानां टेरे एध इतास् द्वे इति भवेत्। अकारस्य मकारस्य च स्थाने अकारश्च मकारश्च टि अकारश्च मकारश्च मिलित्वा टिसंज्ञके भवतः। एधिता एध इतास् द्वे अधुना धी च अत्र धकारादिः प्रत्ययो वर्तते, तस्मात् सकारस्य लोपः, तस्मिन् परे सकारस्य लोपः। एधिताद्वे इति भवेत्। एधिताद्वे नंबर 7452। ह एति प्रथमा विभक्तिः, एति इति सप्तम्यन्तम्, अनुवृत्तिः सः सः इति षष्ठ्यन्तम्, तासस्त्योः लोपः नास्ति, तासस्त्योः षष्ठी द्विवचनम्। एतावत् पर्याप्तमिति मन्ये। सि इति नास्ति अत्र, एति इत्यस्ति तस्मात् सि इति न आगच्छेत्। सि नाम सकारे परे इति, एति इति एकारे परे इत्यर्थः। यदि एकारे परे इति निमित्तम् उच्यते तदा सि सकारे परे इत्यस्य अवकाशः नास्ति। देर् इस् नो ओकेशन्। सि वन् थिङ्ग् इस् सेड् एस् फालोविङ्ग्,
देन अनदर थिंग कैन नॉट फॉलो, दैट्स व्हाई सी कैन नॉट कम. दासस्त्योः दासस्त्योः अंगस्य इत्यपि भवेत् न अपेक्षितम् अत्र. इवन विदाउट दैट इट्स ओके. सः मीन्स सकारस्य, दासस्त्योः सकारस्य स्थाने हः मीन्स हकारः आदेशः एति परे व्हेन एकार फॉलोस एति परे. एति एत तकारः तत्र तपरकरणम् दासस्त्योः सस्यहः स्यात् एति परे. दासस्त्योः सस्य सकारस्य स्थाने हः हकारः आदेशो भवेत् एति परे एकारे परे इत्यर्थः. इतास इट इट प्रत्ययः ई इति तकारः इत. अधुना किं भवेत् इकारस्य स्थाने इत आत्मनेपदानां टेरे इति एकारः आदेशो भवेत्. एध इतास ए इति भवेत्. अत्र एकारः परः वर्तते, तास इत्यस्य सकारस्य लोपः स्यात्. ह न लोपः न, किं भवेत् हकारो भवेत्. ह एति इति हकारस्य आदेशो भवेत्. एध इताहकारः ए एधिताहे एधिताहे वही. तत्रापि टित आत्मनेपदानां टेरे इति वहे इति स्यात्. वहे एधितास्वहे अत्र सकारस्य लोपः न भवेत्. एधितास्वहे तथैव एधितास्महे इति भवे. एधिता एधितारौ एधितारः एधितासे एधितासाथे एधिताध्वे एधिताहे एधितास्वहे एधितास्महे. सकारः सरलः एधिष्यते इति भवेत्. तत्रापि टित आत्मनेपदानां टेरे इट् आगमः एतावुभावपि भवतः. एधिष्यते एधिष्येते एधिष्यन्ते एधिष्यसे एधिष् तत्रापि से आदेशो भवेत्. थासः से इति टित् टित् लकार टित्वात् लकारस्य टित्वात्
एधिष्यसे एधिष्येथे एधिष्येते एधिष्येथे इत्यत्र ई आदेशः स्यात् आतोङितः इति तदपि अस्माभिः पूर्वं दृष्टम् आतोङितः इति आकारस्य स्थाने ई आदेशः स्यात् ततः परं लोपो व्योर्वलि इति यकारस्य लोपः गुणः एतत् सर्वं भवेत् करणीयं वा युष्माभिः क्रियते वा गृहे एधिष्येते एधिष्यते एधिष्येते एधिष्यन्ते एधिष्यसे एधिष्येथे एधिष्यध्वे एधिष्ये अस्तु सर्वैरवगम्यते तत् एवं लृट् लकारः समाप्तः इतः परं किं लुट् लृट् लोट् लकारः अस्माभिः पञ्च एव टित् लकाराः विचार्यन्ते कति टित् लकाराः वर्तन्ते टित् लकाराः कति वर्तन्ते लट् लट् लिट् लुट् लृट् लोट् पञ्च एव अन्यत् किमपि अस्ति वा अन्यः कश्चन लट् लेट् षड् टित् लकाराः षड् वर्तन्ते लेट् अपि टित् एव किन्तु अस्माभिः लेट् न विचार्यते लेट् वेदे वेदे एव लेट् लकारः दृश्यते लौकिके प्रयोगे लेट् लकारः नास्ति वयं लौकिकाः न वैदिकाः तस्मादस्माभिः लेट् लकारः न विचार्यते लोट् अत्र सूत्रं वर्तते आम् एतः आम् एतः आम् इति लुप्तप्रथमाकं पदम् अत्र प्रथमा विभक्तिः न दृश्यते तस्य लोपः एतः इति षष्ठ्यन्तं नंबर 3, 4, 9, 9, 9, 0. लोटः प्रत्ययः वी विल सिंप्लिफाई ऑल दोस थिंग्स प्रत्ययः इत्यादीनि वर्तन्ते किन्तु अस्तु प्रधातोः लस्य लस्य इति न अपेक्षितं लोटः इत्यस्ति धातोः प्रत्ययः परश्च अत्र प्रत्ययः इति नास्ति एतत् सर्वं न अपेक्षितम् आम् इति आदेशः तत्र प्रत्ययत्वं नास्ति लोटः लोटः एतः आम् इत्येव पर्याप्तमिति मन्ये अर्थः लोटः एतः स्थाने आम् स्यात् आम् आदेशः आम् आदेशः स्यात् एकारस्य स्थाने एतः नाम एकारस्य इत्यर्थः लोटः नाम लोडादेशः
यः प्रत्ययः वर्तते लोडादेशस्य लोडादेशः यः प्रत्ययः तस्य एकारस्य स्थाने तस्य एकारस्य स्थाने आम आदेशो भवेत् आमेतः लोट एकारस्य आम स्यात् लोट आदौ लोटः स्थाने किं भवेत् त एध त तकारस्य टित आत्मनेपदानां टेरे इति अकारस्य ए आदेशः भवेत् एध ते इति भवेत् ततः परं अत्र लोडादेशः अयं लोडादेशः तस्य एकारः वर्तते तस्य एकारस्य स्थाने आम आदेशो भवेत् आमेतः इति तस्मात् ताम इति भवेत् एध ताम अत्र अयम् इदं सार्वधातुकम् तिंशित् सार्वधातुकम् इति इदं सार्वधातुकम् सार्वधातुके कर्तरि शप् शप् एध शप् ताम शप् इत्यत्र अ एध ताम एध ताम इति भवेत् एध आताम आताम इत्यस्ति एध आते इति भवेत् पित आत्मनेपदानां टेरे इति ततः परं आमेतः इति एध आताम इत्येव भवेत् आमेतः एकारस्य स्थाने पुनरपि आम तस्माद् आताम इत्येव भवेत् अधुना शप् एध अ आताम अयम् अस्य अङ्गः अत् अकारान्तः अकारान्तम् अङ्गम् इदं तस्मात् परः आकारः वर्तते तस्य आकारस्य स्थाने इ इ आदेशः स्यात् आतो ङितः इदं ङित् सार्वधातुकमपित् इति अस्य ङित्वं वर्तते आतो ङितः एध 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 इ ताम इति भवेत् लोपो व्योर्वलि इति यकारस्य लोपो भवेत् लोपो व्योर्वलि इति यकारस्य लोपः एध इताम एध इताम अत्र अकारः वर्तते
अत्र अ इ एतयोः आद्गुणः आद्गुणः इति गुणः एधे ताम् एधे ताम् एधताम् एधे ताम् थाने झोन्तः इति एध अन्त इति भवेत् तित आत्मनेपदानां टेरे एध अन्ते आमेतः इति एध अन्ताम् अन्ताम् अधुना किं स्यात् शप् एध अ अन्ताम् अनयोरुभयोः अकारयोः किं भवेत् अतो गुणे इति एकादेशो भवेत् एधन्ताम् अतो गुणे इति एकादेशः पररूप एकादेशः एधन्ताम् एधताम् एधेताम् एधन्ताम् मध्यमपुरुषे किञ्चित् सूत्रम् अपेक्षितं सवाभ्यां वामौ सवाभ्याम् इति पञ्चम्यन्तं पदं वामौ प्रथमान्तं नंबर 491 लोटः एतः पर्याप्तम् लोटः एत लोटः सवाभ्यां परस्य सवाभ्यां परस्य लोटः एतः स्थाने व अमौ स्तः अमौ आदेशो भवतः स वाभ्यां परस्य नाम सकारस्य वकारस्य च सकारात् वकारादपि परस्य लोटः एकारस्य स्थाने एतौ आदेशौ भवतः सवाभ्यां वामौ सवाभ्यां परस्य लोडेतः क्रमात् व अमौ स्तः अत्र अम् इति ह्रस्व अम् अम् अक अम् इत्यत्र अकारः ह्रस्वः वर्तते न तु आम् इति दीर्घः व इत्यत्र वकारश्च अकारश्च उभावपि आदेशावेव भवतः न केवलः वकारः वकारश्च अकारश्च व इति पादः आम् एतः आमेतः इत्यस्य अपवादोऽयम् मध्यमपुरुषे एध
किं थास थास इत्यस्ति थासः से इति से आदेशो भवेत् एध से इति अधुना सकारः वर्तते सकारात् परः एकारः वर्तते सकारात् परस्य एकारस्य स्थाने व आदेशः तत्र क्रमात् अत्र क्रमादित्यस्ति खलु अस्माभिः अत्र व्याख्याने क्रमादिति दृष्टं सवाभ्यां परस्य लोट् एतः क्रमात् व अमौ भवतः नाम क्रमात् नाम सकारात् वका व भवेत् न वकारः व इति भवेत् व इति वर्णद्वयं वर्तते तत्र तस्मात् व इति भवेत् व वकारात् अम् इति भवेत् वकारात् परस्य एतः अम् इति भवेत् सकारात् परस्य एतः व इति भवेत् यथासङ्ख्यमनुदेशसमानाम् इति क्रमात् सवाभ्यां वामौ एध स्व अत्र व इति स्व अधुना शप् एध अ स्व एधस्व एधस्व आम् अत्रापि पुनरपि आथामित्येव भवेत् कथम् इत आत्मनेपदानां टेरे इति आथे इति भवेत् आमेतः इति पुनरपि आथामित्येव भवेत् तस्मात् एधाथां सब् आथां ततः परं न एध एधा आथाम अत्र शप शप आथाम एधा आथाम अत्र आतोङितः इति आ इत्यस्य ई लोपो व्यो व्यो व्योर्वली इति यकारस्य लोपः गुणः एतत् सर्वं निर्वर्त्य एधेथाम तत्र लोपो व्योर्वली इति नास्ति लोपो व्योर्वलि इति न भवेत् एध प्लस् एध प्लस् अत्र ई आदेशः थाम् लोपव्योर्वलीति भवेत् यकारस्य लोपो भवेत् लोपव्योर्वलीति एधे थां गुणः एधे थाम् थाम् एध ध्वम् अत्र शप् अपि अस्ति एतत् सर्वं निर्वर्तितं ध्वम् अत्र ध्वम् इत्यत्र किं भवेत् द्वे इति भवेत् टित आत्मनेपदानां टेरे एध द्वे इति भवेत् अत्र वकारः वर्तते वकारात् परं वकारात् परः एकारः वर्तते तस्मात् सवाभ्यां वा अमौ वकारात् परस्य ए इत्यस्य अम् आदेशो भवेत् तस्मात् पुनरपि ध्वम् इत्येव भवेत् एध ध्वम्
तस्मादेव तत्र सवाभ्याम वामव इति सूत्रम वर्तते, अन्यथा तस्य प्रयोजनम नास्ति। यदि अत्र एकारस्य स्थाने अम् न विहितः तर्हि एधध्वाम इति भवेत्, एधध्वाम इति स्यात्, एधध्वम्। तम एत ऐ इति, एत ऐ उक्त प्रथमांक नंबर 3, 4, 23 लोटः उत्तमस्य एतः स्थाने ऐ आदेशः भवेत्। लोटः उत्तमस्य, ओके, तावदेव पर्याप्तम् इति मन्ये। उत्तमस्य, उत्तमस्य नाम उत्तमपुरुषस्य, एतः लोटः उत्तमस्य अवयवस्य, अयम् उत्तमस्य इति अवयवषष्ठी, तस्य अवयवस्य, एतः उत्तमस्य एतयोः सामानाधिकरण्यं नास्ति। यदि एतयोः सामानाधिकरण्यं स्यात् तर्हि अनिष्टः स्यात्। सामानाधिकरण्यं नाम किम्? उत्तमपुरुषप्रत्ययः एव एकारः इति अर्थः स्यात्। एकारः उत्तमपुरुषप्रत्ययः एव न भवति, प्रत्ययस्य अवयवः भवति। अवयवस्य एतः स्थाने, तस्मादयम् अत्र सामानाधिकरण्यं नास्ति, षष्ठी सामानाधिकरण्ये षष्ठी नास्ति, अवयवषष्ठी वर्तते। यथा अहं दृष्टान्तं प्रदर्शयामि, रामस्य पुत्रस्य नाम लवः इति, रामस्य पुत्रस्य नाम लवः इति। अत्र रामस्य पुत्रस्य एतयोः षष्ठ्योः सामानाधिकरण्यं वर्तते वा? नास्ति, व्यधिकरणे वर्तते। अत्र रामस्य अयं षष्ठी एतयोः सम्बन्धं वदति, एतयोः रामपुत्र एतयोः सम्बन्धः अनेन षष्ठ्या उच्यते, अनया षष्ठ्या षष्ठीविभक्त्या उच्यते। अत्र अनया षष्ठ्या कः सम्बन्धः उच्यते? पुत्र लव एतयोः सम्बन्धः, पुत्र पुत्रस्य नाम, पुत्र नाम एतयोः सम्बन्धः अनया षष्ठ्या अभिधीयते। तस्मादनयोः षष्ठ्योः सामानाधिकरण्यं नास्ति। एकस्याः षष्ठ्याः अर्थः पितृपुत्रयोः सम्बन्धः, अन्यस्याः षष्ठ्याः अर्थः पुत्रनामयोः सम्बन्धः, पुत्रतन्नामयोः सम्बन्धः, नाम अभिधान अभिधेययोः सम्बन्धः। न
नाम नामवतोः संबंधः अभिधान अभिधेय संबंधः इति गच्छति। तस्माद् अनयोः षष्ठ्योः सामानाधिकरण्यं नास्ति, तयोः वैयधिकरण्यं वर्तते। वैयधिकरण्यं नाम द्वयोः अधिकरणे भिन्ने व्यधिकरणो भवतः, षष्ठी व्यधिकरणे भवतः, षष्ठ्यो व्यधिकरणो भवतः। किन्तु कदाचित् षष्ठ्योः सामानाधिकरण्यमपि स्यात्, यथा दाशरथेः रामस्य पुत्रः लवः इति। दाशरथेः रामस्य पुत्रः लवः, अत्र दाशरथिः नाम रामः एव, अयं षष्ठी किं वदति? अस्य अस्याः षष्ठ्याः अर्थः कः? अस्याः षष्ठ्याः अर्थः पृच्छ्यते मया। हा, षष्ठी सम्बन्धे वर्तते खलु, एतयोः सम्बन्धः अनया षष्ठ्या कथ्यते खलु। किं पितृपुत्रयोः सम्बन्धः, जन्यजनकसम्बन्धः अनया षष्ठ्या कथ्यते। अस्याः षष्ठ्याः अर्थः अयमेव, अस्याः षष्ठ्याः अन्यः अर्थः नास्ति। अनया षष्ठ्या अपेक्ष्या अस्याः षष्ठ्याः, अस्याः षष्ठ्याः अपेक्ष्या अस्याः षष्ठ्याः अन्यः सम्बन्धः, अन्यः अर्थः नास्ति। तस्य एक एव सम्बन्धः, यस्मादयम् अस्य विशेषणं भवति, इदम् अस्य विशेषणं भवति, तस्मादत्रापि षष्ठी वर्तते। विशेषणविशेष्ययोः सामानाधिकरण्यात् तस्मादस्यापि सम्बन्धः समानः एव। तस्मात् एते षष्ठी षष्ठ्यौ समानाधिकरणे स्तः, समानाधिकरणौ स्तः, समानाधिकरणे षष्ठी। यदा द्वयोः शब्दयोः अर्थः एकः एव स्यात्, तदा तौ शब्दौ समानाधिकरणौ इत्युच्यते। तत्र अनयोः षष्ठ्योः अधुना सामानाधिकरण्यं वर्तते। अत्रापि किं भवति? अत्र सामानाधिकरण्यं वर्तते वा? अत्रापि सामानाधिकरण्यं नास्ति। लोटः नाम लोड् आदेशस्य इत्यर्थः, लोड् आदेशस्य उत्तमपुरुषस्य अवयवः, अत्र अयं षष्ठी अवयवः इति। अवयवस्य एतः स्थाने किम् आदेशः कः? ऐ, ऐ आदेशः। एध दन्न लिखत, एध एध अ अत्र शप् अप्यस्ति, इ इट् इड्वहिमहिं इति इट्, इटः स्थाने आदौ एकारः आदेशो भवेत्, इत आत्मनेपदानां टेरे इति, एध ए इति भवेत्। एकारस्य स्थाने आम् आदेशः प्राप्तः, आमेतः इति आम् आदेशः प्राप्तः, किन्तु तस्य अपवादोऽयम्,
एत ऐ इति एत ऐ इति ऐकारः आदेशः एध ऐ इति अत्र अन्यत् किञ्चित् वर्तते किम् आडुत्तमस्य पिच्चा इत्यस्ति आडुत्तमस्य पिच्चा आडुत्तमस्य पिच्चा लोट् उत्तमस्य उत्तमपुरुषस्य लोडादेशस्य अवयवः आट् भवति एध आट ऐ इति भवेत् आ ऐ एतयोः वृद्धिः एकादेशो भवेत् आटश्च इत्यस्ति आटश्च इति वृद्धिः एध ऐ ऐ इति वृद्धिः उभयोरपि ततः परम् अ एतयोः पुनरपि वृद्धिः वृद्धिरेचि इति आटश्च इति प्रथमतः वृद्धिः ततः परम् एत वृद्धिरेचि इति वृद्धिः तस्माद् एधै इति भवेत् एधै एधै इति एध वहे इति भवेत् ततः परम् एत ऐ अत्रापि लोटः अवयवः एकारः वर्तते उत्तमपुरुषः तस्मात् एत ऐ इति एध वहै इति भवेत् आडुत्तमस्य पिच्च एध आट् आवहै अत्र सवर्णदीर्घः एधावहै तथैव एधामहै इत्यपि लोड् उत्तमस्य एत ऐ स्यात् लोड् उत्तमस्य लोडादेशस्य उत्तमस्य एतः स्थाने ऐ आदेशः स्यात् एधै एधावहै एधामहै आटश्च आटश्च तत्तु अन्यत् अत्रापि आटश्च अस्ति किन्तु अयम् आटश्च इति यः उक्तः सः अन्यस्य कृते वर्तते तत्परं पश्यामः नृत्तावसाने नटराजराजो ननादढक्कां नव पञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।